जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च। अग्निहोत्रि महोदयः बहु सात्विकः अपि। मम जातिः न ज्ञायते, मम कुलं येन केनापि न ज्ञायते। श्रेष्ठा जातिः नास्ति चेत् संस्कारः कथम् उत्पन्नः भवति? रामायणे श्रीरामः कथानायक लोकापवादो बलवान् मतो मे श्रीरामचन्द्रः एव उक्तवान्। हत्या कथं संमृता? सः अधिकारं प्राप्तुं यत्किमपि कार्यं कर्तुं सिद्धः भवति। मम अन्यत् किम् आवश्यककर्ण? राज्यं वा कोशं वा सैन्यं वा? दयध्वं। तस्य दत्तवचनस्य पालन एव प्रमुखा आसीत्। दत्तम् मम ललाटः तमसोमा ज्योतिर्गमय, इट् इस् ए सेक्युलर् मन्त्र। अतीव अन्वेषण कृतवन्तः। यस्मिन् कस्मिन्नपि दुर्व्यसने आसक्तिः नास्ति वा? दाम्यताम्। यत्र ताडितुं शक्यते तत्रैव ताडयामि। अहं रथं त्यक्त्वा गच्छामि। भो तमण्णा, भवान् कृतज्ञः अस्ति। भगवद्गीता टीचर्स्, हजारो वर्षों से उदार चरिता नाम तु वसुधैव कुटुम्बकम्। महात्मा गांधी की बात कितनी सटीक लगती है। विश्वनाथस्य दर्शन करणीयम्, तव नामधेयम् प्रबोधः इति। अस्याः खलु अधरः किसलय रागः, कोमलविटपानुकारिणी बाहुः, कुसुममिव यौवनम् अङ्गेषु सन्नः। नाम इयम् कुलपतेः असवर्णक्षेत्रसम्भवा स्यात्। बोधस्तु निष्कल्मषः, सः केवल ज्ञानापेक्षया। ओम् शान्तिः शान्तिः शान्तिः। अस्मिन् दिव्यतत्त्वे भवान् लीनः।